अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ಪಾದುಕಾ ಸಹಸ್ರ 811ನೇ ಶ್ಲೋಕದಿಂದ 840 ತನಕ ಜೊತೆನಲ್ಲಿ ಹೇಳೋಣ. 27ನೇದು ಸಪ್ತವಿಂಶತಿ ರೇಖಾ ಪದ್ಧತಿ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಸೂಚಯಂತಿ ಸ್ವರೇಖಾಭಿರನಾಲೇಖ್ಯ ಸರಸ್ವತೀಂ ಅಲೇಖನೀಯ ಸೌಂದರ್ಯಾಮಾಶ್ರಯೇ ಶೌರಿ ಪಾದುಕಾಂ. ಮಣಿಮೌಲಿ ನಿಘರ್ಷಣಾತ್ ಸುರಾಣಾಂ ವಹಸೆ ಕಾಂಚನ ಪಾದುಕೆ ವಿಚಿತ್ರಂ ಕಮಲಾಪತಿ ಪಾದ ಪದ್ಮಯೋಗಾತ್ ಅಪರಂ ಲಕ್ಷ್ಮಣಮಾಧಿರಾಜ್ಯಸಾರಂ. ಅಭಿತೋ ಮಣಿಪಾದುಕೆ ಸ್ಫುರಂತ್ಯಾಸ್ತವ ರೇಖಾ ವಿತತೇಸ್ತಥಾ ವಿಧಾಯೋಃ ಮುರವೈರಿಪದಾರವಿಂದರೂಢೈರನುಕಲ್ಪಾಯಿತುಮಾಧಿರಾಜ್ಯಚಿಹ್ನೈಃ ರೇಖಯಾ ವಿನಮತಾಂ ದಿವೌಕಸಾಂ ಮೌಲಿರತ್ನಮಕರೀ ಮುಖೋತ್ಥಯಾ. ಪಾದುಕೆ ವಹಸಿ ನೂನಮದ್ಭುತಂ ಶೌರಿಪಾದಪರಿಭೋಗಲಕ್ಷಣಂ. ತ್ರಿದಶಮಕುಟರತ್ನೋಲ್ಲೇಖರೇಖಾಪದೇಶಾತ್ ಪರಿಣಮಯಸಿ ಪುಂಸಾಂ ಪಾದುಕೆ ಮೂರ್ಧ್ನಿ ಲಗ್ನಾ. ನರಕಮಥನ ಸೇವಾ ಸಂಪದಂ ಸಾಧಯಿತ್ರಿ ನಿಯತಿ ವಿಲಿಖಿತಾನಾಂ ನಿಷ್ಕೃತಿಂ ದುರ್ಲಿಪೀನಾಂ. ಪದಕಮಲತಲಾಂತಃ ಸಂಶ್ರಿತಾನ್ಯಾತಪತ್ರಧ್ವಜ ಸರಸಿಜ ಮುಖ್ಯಾನ್ಯೈಶ್ವರೀ ಲಕ್ಷಣಾನಿ ಅವಗಮಯಸಿ ಶೌರೇಃ ಪಾದುಕೆ ಮಾದೃಶಾನಾಂ ಉಪರಿ ಪರಿಣಿತೈಃ ಸ್ವೈರ್ದೇವಿ ರೇಖಾ ವಿಶೇಷೈಃ. ಸ್ನಾತಾ ಪದಾವನಿ ಚಿರಂ ಪರಿಭುಜ್ಯ ಮುಕ್ತಾ ಪಾದೇನ ರಂಗ ನೃಪತೇಃ ಶುಭ ಲಕ್ಷಣೇನ. ರೇಖಾಂತರೈರ್ನವನವೈರುಪಶೋಭಸೇ ತ್ವಂ ಸಂಸ್ಕಾರ ಚಂದನ ವಿಲೇಪನ ಪಂಕಲಗ್ನೈಃ. ಭಕ್ತ್ಯಾ ಮೋಹ ಪ್ರಣಮತಾಂ ತ್ರಿದಶೇಶ್ವರಾಣಾಂ ಕೋಟೀರಕೋಟಿಕಷಣಾದುಪಜಾಯಮಾನೈಃ. ಆಭಾತಿ ಶೌರಿ ಚರಣಾದಧಿಕಾನುಭಾವ ರೇಖಾಶತೈಸ್ತವ ಪದಾವನಿ ಕಾಪಿ ರೇಖಾ. ಪಾದಾವನಿ ಪ್ರತಿಪರಂ ಪರಮಸ್ಯ ಪುಂಸಃ ಪಾದೋರವಿಂದ ಪರಿಭೋಗ ವಿಶೇಷಯೋಗ್ಯ. ಸ್ವಾಭಾವಿಕಾನ್ ಸುಭಗ ಭಕ್ತಿ ವಿಶೇಷ ದೃಶ್ಯಾತ್ ರೇಖಾತ್ಮಕಾನ್ ವಾಸಿ ಪತ್ರಲತಾ ವಿಶೇಷಾನ್. ರೇಖಾಪದೇಶ ತಸ್ತ್ವಂ ಪ್ರಶಮಯಿತುಂ ಪ್ರಳಯ ವಿಪ್ಲವಾಶಂಕಾಂ ವಹಸಿ ಮಧುಜಿತ್ ಪದಾವನಿ ಮನ್ಯೆ ನಿಗಮಸ್ಯ ಮಾತೃಕಾಲೇಖ್ಯಂ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಇತಿ ರೇಖಾ ಪದ್ಧತಿ ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಚರಣಾರವಿಂದೋ ಸಮರ್ಪಯಾಮಿ. ಅಥ ಅಷ್ಟಾವಿಂಶತಿ ಸುಭಾಷಿತ ಪದ್ಧತಿ. ಕಲಾಸು ಕಾಷ್ಠಾಮಾತಿಷ್ಠನ್ ಭುಮ್ನೆ ಸಂಬಂಧಿನಾಮಪಿ ಪಾದುಕಾರಂಗಧುರ್ಯಸ್ಯ ಭರತಾರಧ್ಯತಾಂ ಗತ. ಸಂತಃ ಪರದೇಶ ವಿಭಾಗ ಶೂನ್ಯ ಅಂತಃ ಸರ್ವೃತ್ತಿ ಮನಘಾಂ ನ ಪರಿತ್ಯಜಂತಿ. ರಾಜ್ಯೇವನೇ ಚ ರಘುಪುಂಗವ ಪಾದರಕ್ಷಾ ನೈಜಂ ಜಹೋ ನ ಖಲು ಕಂಟಕ ಶೋಧನಂ ತತ್. ಬ್ರಹ್ಮಾಸ್ತ್ರತಾಮದಿ ಜಗಾಮ ತೃಣಂ ಪ್ರಯುಕ್ತಂ ಪುಣ್ಯಂ ಶರವ್ಯಮಭವತ್ ಪಯಸಾಂ ನಿಧಿರ್ವ. ಪೃಥ್ವೀಂ ಶಶಾಸ ಪರಿಮುಕ್ತ ಪದಂ ಪದತ್ನಂ ಕಿಂ ವಾ ನ ಕಿಂ ಭವತಿ ಕೇಲಿ ವಿಧೌ ವಿಭೂನಾಂ. ಅನ್ಯೇಷು ಸತ್ಸ್ವಪಿ ನರೇಂದ್ರ ಸುತೇಷು ದೈವಾತ್ ಭ್ರಷ್ಟಃ ಪದಾದಧಿಕರೋತಿ ಪದಂ ಪದಾರ್ಘಃ. ಭ್ರಷ್ಟಃ ಪದಾದಧಿಕರೋತಿ ಪದಂ ಪದಾರ್ಘಃ. ಪ್ರಾಯೋ ನಿದರ್ಶ್ಯೇತಿ ತತ್ ಪ್ರಥಮೋ ರಘೂಣಾಂ ತತ್ಪಾದಯೋಃ ಪ್ರತಿನಿಧಿ ಮಣಿಪಾದುಕೆ ವಾ. ಚರಣಮನಘವೃತ್ತೇಃ ಕಸ್ಯಚಿತ್ ಪ್ರಾಪ್ಯ ನಿತ್ಯಂ ಸಕಲಭುವನಗುಪ್ತೈಃ ಸತ್ಪತೆ ವರ್ತತೆ ಯಃ. ನರಪತಿ ಬಹುಮಾನಂ ಪಾದುಕೆ ವಾಧಿಗಚ್ಚನ್ ಸ ಭವತಿ ಸಮಯೇಷು ಪ್ರೇಕ್ಷಿತಜ್ಞೈರುಪಾಸ್ಯಃ. कामे राज्यं पितुरभिमतं सम्मतं च प्रजानां माता मुव्रेतदिह भरते सत्यवादी ददौ च। चिन्तातीतः समजनि तदा पादुकाग्र्याभिषेक दुर्विज्ञानस्वहृदयमहो दैवमत्र प्रमाणम्। नातिक्रामेच्चरणवहनात् पादुकापादपीठं यद्वासन्नं परमिह सदा भाति राजासनस्य। पूर्वत्रैव प्रणिहितमभूत् हन्त रामेण राज्यं शङ्के भर्तुर्बहुमतिपदं विक्रमे साहचर्यम्। प्रतिपदचपलापि पादुका रघुपतिना स्वपदे निवेशिता समजनि निवृतस्थितिस्तदा भवति गुणः क्रियमभ्युपेयुषाम्। गतिहेतुरभूत् क्वचित् पदे स्थितिहेतुर्मणिपादुका क्वचित् न हि वस्तुषु शक्तिनिष्ठया नियतिर्केवलमीश्वरेच्छया। न हि वस्तु तु शक्तिनिश्चयर्नियतिः केवलमीश्वरेच्छया। अधरीकृतोऽपि महता तमेव सेवेत सादरं भोष्णुः अलभत समये रामात् पादाक्रान्तापि पादुका राज्यम्। श्रीरङ्गनाथदेवाय पादुकाभ्यां नमः। इति सुभाषितपद्धति श्रीरङ्गनाथदेव चरणारविन्दं समर्पयामि। अथ ಏಕೋನತ್ರಿಂಶ ಪ್ರಕೀರ್ಣ ಪದ್ಧತಿ 29 ಒಂದು ಕಡಿಮೆ 30. ವಿಧೌ ಪ್ರವೃತ್ತೆ ಯದ್ದ್ರವ್ಯಂ ಗುಣ ಸಂಸ್ಕಾರ ನಾಮಭಿಃ ಶ್ರೇಯಃ ಸಾಧನಮಾಮ್ನಾತಂ ತತ್ಪದತ್ರಂ ತಥಾಸ್ತು ಮೇ. ಮಧುರಸ್ಮಿತರಮ್ಯಂ ಶ್ರೀ ವಿಶಸಿ ವ್ಯಂಜಿತ ಮಂಜುಲ ಪ್ರಣೋದ सहरङ्ग नृपेण वासगेहं तनुमध्यामणिपादुके त्वमेका। शुभशब्दविशेषसंश्रिताभिर्भवती शौरिपदावनिक्रियाभिः अनुतिष्ठति नूनमाश्रितानाम् अखिलोपद्रव शान्तिकं नवीनम्। मणिभिर्मधुवैरिपादरक्षे भवती विक्रमणे प्रवर्धमाना युगपद्भवतां युगान्तकाले दिवि लक्ष्मीं विदधे दिवाकराणां। मञ्जुस्वना मणिमयूखकलापिनीं त्वां दृष्ट्वा कपर्दसविधे विनिवेश्यमानां गूढीभवन्ति गरुडध्वजपादरक्षे उत्कारवन्ति पुरवैरिविभूषणानि। मध्ये परिस्फुरितनिर्मलचन्द्रतारा प्रान्तेषु रत्ननिकरेण विचित्रवर्णा। पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं चक्षुर्वशीकरणयन्त्रविशेषशङ्काम्। पादेन रङ्गनृपतेः परिभुज्यमानः मुक्ताफलप्रकटितः समवारिबिन्दुः उत्कण्टकामणिमयूखशतैरुदग्रैः सीत्कारिणीव चरणामनिषिञ्जितैस्त्वं दूरप्रसारितकरानिदैर्मणीनाम् आयाति दैत्यरिपुरित्यसकृद्ब्रुवाण दैत्येश्वरानभिमुखान् जनितानुकम्प मन्ये निवारयसि माधव पादुके त्वम्। अच्छेद्यरश्मिनियतक्रमरत्नधुर्या निष्कम्पकूर्भरनिभं ददती प्रतीकं क्रीडागतेषु मधुचित्पदपद्मलक्ष्म्याः कर्णीरथस्त्वमसि काञ्चनपादरक्षे। मञ्जुस्वनामरकतोपलमेचकाङ्गी शोणाश्मतुण्डरचिरामणिपादुके त्वं पद्माविहाररसिकस्य परस्य यूनः पर्यायतां भजसि ಪಂಜರಶಾರಿಕಾಣಾಂ. ಮುಂದಕ್ಕೆ ಎರಡೆರಡು ಲೈನ್. ಶೋಣೋಪಲೈಶ್ಚರಣರಕ್ಷಿಣಿ ಸಂಶ್ರಿತೇಷು ಛಾಯಾತ್ಮನ ಮರಕತೇಷು ತವಾವಗಾಢಃ. ಶೋಣೋಪಲೈಶ್ಚರಣರಕ್ಷಿಣಿ ಸಂಶ್ರಿತೇಷು ಛಾಯಾತ್ಮನ ಮರಕತೇಷು ತವಾವಗಾಢಃ. ಸಿಂಪಲ್ ಅದಿಲ್ಲ. ಶೋಣೋಪಲೈಶ್ಚರಣರಕ್ಷಿಣಿ ಸಂಶ್ರಿತೇಷು ಛಾಯಾತ್ಮನ ಮರಕತೇಷು ತವಾವಗಾಢಃ. ಅನ್ವೇತಿ ಶೌರಿರಭಿತಃ ಫಲಪಂಕ್ತಿ ಶೋಭಿನ್ಯಾತ್ಮಾನಮೇವ ಶಯಿತುಂ ಶಯಿತಂ ವಟಪತ್ರ ಮಧ್ಯೆ. अन्वेति शौरिरभिधिपलपङ्क्तिशोभिम् आत्मानमेव शयितुं वटपत्रमध्ये। अन्वेति शौरिरभिधिपलपङ्क्तिशोभिनि आत्मानमेव शयितं वटपत्रमध्ये। शोभिनी प्लस् आत्मानं शोभिन्यात्मानमेव शयितं। शोभिन्यात्मानमेव शयितं वटपत्रमध्ये। शोभिन्यात्मानमेव शयितं वटपत्रमध्ये। स्फीतं पदावनि तव स्नपनार्द्रमूर्तेः आसागरं ततमभून्मणिरश्मिजालम्। स्फीतं पदावनि तव स्तपनार्द्रमूर्तेः आसागरं ततमभून्मणिरश्मिजालम्। स्फीतं पदावनि तव स्नपनार्द्रमूर्तेः आसागरं ततमभून्मणिरश्मिजालम्। लीलोचितं रघुसुतस्य शरव्यमासन् यातूनि यस्य वलयेन विवेष्टितानि। लीलोचितं रघुसुतस्य शरव्यमासन् यातूनि यस्य वलयेन विवेष्टितानि। लीलोचितं रघुसुतस्य शरव्यमासन् यातूनि यस्य वलयेन विवेष्टितानि। रत्नांशुभिस्तव सदा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु। रत्नांशुभिस्तव तदा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु। रत्नांशुभिस्तव तदा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु। मगस्मिकागतमदर्शि महौषधित्वं साकेतपत्तनसमीपगुहां द्रुमाणाम्। आकस्मिकागतमदर्शि महौषधित्वं साकेतपत्तनसमीपरुहां द्रुमाणाम्। आकस्मिकागतमदर्शि महौषधित्वं साकेतपत्तनसमीपरुहां द्रुमाणाम्। रामे वनं दशरथे च दिवं प्रयाथे निर्दूतविश्वतिमिरा सहसा बभूव। रामे वनं दशरथे च दिवं प्रयाते निर्धूतविश्वतिमिरा सहसा बभूव। रामे वनं दशरथे च दिवं प्रयाते निर्धूतविश्वतिमिरा सहसा बभूव। भूयिष्ठरत्नकिरणा भवती रघूणां भूयः प्रतापतपनोदय पूर्वसन्ध्या। भूयिष्ठरत्नकिरणा भवती रघूणां भूयः प्रतापतपनोदय पूर्वसन्ध्या। भूयिष्ठरत्नकिरणा भवती रघूणां भूयः प्रतापतपनोदय पूर्वसन्ध्या। प्रीतेन देवी विभुना प्रतिपादनीयां पादावनि प्रतिपदोदितमञ्जुनादाम्। प्रीतेन देवी विभुना प्रतिपादनीयां पादावनि प्रतिपदोदितमञ्जुनादम्। प्रीतेन देवी विभुना प्रतिपादनीयां पादावनि प्रतिपदोदितमञ्जुनादाम्। विद्यां विदुर्भगवतः प्रतिपादनार्थां पारायणागमपयोनिधि पारगास्त्वाम्। विद्यां विदुर्भगवतः प्रतिपादनार्हां पारायणागमपयोनिधि पारगास्त्वाम्। विद्यां विदुर्भगवतः प्रतिपादनार्हां पारायणागमनपयोनिधि पारगास्त्वाम्। ಎಕ್ಸಸೈಸ್ ಬಳ್ಳ ಪಾರಾಯಣ ಗಮನ ನಕರ ಇಲ್ಲ ಅಲ್ಲಿ। ಪಾರಾಯಣಾಗಮಪಯೋನಿಧಿ। ಪಾರಾಯಣಾಗಮಪಯೋನಿಧಿ ಪಾರಗಾಸ್ತ್ವಾಂ। मुक्तांशुके सरवती स्थिरवज्रदंशा प्रह्लाद संपदनुरूप हिरण्यभेदा। मुक्तांशुके सरवती स्थिरवज्रदंष्ट्रा प्रह्लाद संपदनुरूप हिरण्यभेद। मुक्तांशुके सरवती स्थिरवज्रदंष्ट्रा प्रह्लाद संपदनुरूप हिरण्यभेद। मूर्तिश्रियो भवसि माधव पादरक्षे नाथस्य नूनमुचिता नरसिंहमूर्तेः। मूर्तिश्रियो भवसि माधव पादरक्षे नाथस्य नूनमुचिता नरसिंहमूर्तेः। मूर्धेस्त्रियो भवसि माधवपादरक्षे नाथस्य नूनमुचिता नरसिंहमूर्तेः। सम्भावयन्ति कवयश्चतुरप्रचारां मञ्जुस्वनमहितमौक्तिकपत्रलाङ्गीम्। सम्भावयन्ति कवयश्चतुरप्रचारां मञ्जुस्वनां महितमौक्तिकपत्रलाङ्गीम्। सम्भावयन्ति कवयश्चतुरप्रचारां मञ्जुस्वनां महितमौक्तिकपत्रलाङ्गीम्। स्वाधीन सर्वभुवनां मणिपादुके त्वां रङ्गादिराजपदपङ्कजराजहंसीम्। स्वाधीन सर्वभुवनां मणिपादुके त्वां रङ्गाधिराजपदपङ्कजराजहंसीम्। स्वाधीन सर्वभुवनां मणिपादुके त्वां रङ्गाधिराजपदपङ्कजराजहंसीम्। मुक्तामयूखरुचिरां मणिपादरक्षे मञ्जुस्वना मणिविराहितवर्णवर्गाम्। मुक्तामयूखरुचिरां मणिपादरक्षे मञ्जस्वनां मणिभिराहितवर्णवर्गाम्। मुक्तामयूखरुचिरां मणिपादरक्षे मञ्जस्वनां मणिभिराहितवर्णवर्गाम्। मन्ये मुकुन्द पदपद्ममधुव्रतीनाम् अन्यामकृत्रिम गिरामधिदेवतां त्वाम्। मन्ये मुकुन्द पदपद्ममधुव्रतीनाम् अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। मन्ये मुकुन्द पदपद्ममधुव्रतीनाम् अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। अन्यामकृत्रिम सरिना अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। अन्यामकृत्रिम अन्यामकृत्रिम गिराम अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। अन्यामकृत्रिम गिराम अधिदेवतां त्वाम्। आसाद्य केकयसुत वरदानमूलं कालं प्रदोषम् अनिरीक्ष्य समासहायम्। आसाद्य केकयसुत वरदानमूलं कालं प्रदोषमनिरीक्ष्य रमासहायम्। आसाद्य केकयसुत वरदानमूलं कालं प्रदोषमनिरीक्ष्य रमासहायम्। मञ्जुनादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनमवर्तयस्त्वम्। मञ्जप्रणादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनमवर्तयस्त्वम्। मञ्जप्रणादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनमवर्तयस्त्वम्। वैदूर्यरम्यसलिला महिता मरुद्भिश्चायावतिर्मरकतोपलरश्मिजालैः। वैढूर्यरम्यसलिला महिता मरुद्भिः छायावती मरकतोपलरश्मिजालैः। वैढूर्यरम्यसलिला महिता मरुद्भिः छायावती मरकतोपलरश्मिजालैः। अश्रान्तमोहपदवीपथिकस्य जन्तोः विश्रान्ति भूमिरिव शौरिपदावनित्वम्। अश्रान्तमोहपदवीपथिकस्य जन्तोः विश्रान्ति भूमिरिव शौरिपदावनित्वम्। अश्रान्तमोहपदवीपथिकस्य जन्तोः विश्रान्ति भूमिरिव शौरिपदावनित्वम्। आद्योरगुक्षितिभुजामभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः। आद्योरघक्षितिभुजाम् अभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः। आद्योरघक्षितिभुजाम् अभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः। मन्दीचकार तपनो व्यपनीतभीतिः मन्दोदरी वदनचन्द्रमसौ मयूखान्। मन्दीचकार तपनो व्यपनीतभीतिः मन्दोदरी वदनचन्द्रमसो मयूखान्। मन्दीचकार तपनो व्यपनीतभीतिः मण्डोदरी वदन चन्द्रमसो मयूखान्। मान्या समस्त जगतां मणिभङ्गनीला पादे निसर्गघटिता मणिपादुके त्वम्। मान्या समस्त जगतां मणिभङ्गनीला पादे निसर्गघटिता मणिपादुके त्वम्। मान्या समस्त जगतां मणिभङ्गनीला पादे निसर्गघटिता मणिपादुके त्वम्। अन्तःपुरेषु ललितानि गतागतानि छायेव रङ्गनृपतेरनुवर्तसे त्वम्। अन्तःपुरेषु ललितानि गतागतानि छायेव रङ्गनृपतेरनुवर्तसे त्वम्। अन्तःपुरेषु ललितानि गतागतानि छायेव रङ्गनृपतेरनुवर्तसे त्वम्। रङ्गाधिराजपदपङ्कजमाश्रयन्ति हैमी स्वयं परिगता हरिनीलरत्नैः। रङ्गाधिराजपदपङ्कजमाश्रयन्ति हैमी स्वयं परिगता हरिनीलरत्नैः। रङ्गाधिराजपदपङ्कजमाश्रयन्ति हैमी स्वयं परिगता हरिनीलरत्नैः। सम्भाव्यसे सुहृदिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुताधरण्योः। सम्भाव्यसे सुकृतिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुताधरण्योः। सम्भाव्यसे सुकृतिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुताधरण्योः। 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 अभ्यर्चिता सुमनसा निवहैरजस्रं मुक्तारुणोपलनखाङ्गुलिपल्लवश्रीः। अभ्यर्चिता सुमनसां निवहैरजस्रं मुक्तारुणोपलनखाङ्गुलिपल्लवश्रीः। अभ्यर्चिता सुमनसां निवहैरजस्रं मुक्तारुणोपलनखाङ्गुलिपल्लवश्रीः। श्रेयस्करीं मुरविदश्चरणद्वयीव कान्तिं समाश्रयसि काञ्चन पादुके त्वम्। श्रेयस्करीं मुरभिधश्चरणद्वयीव कान्तिं समाश्रयसि काञ्चन पादुके त्वम्। श्रेयस्करीं मुरभिधश्चरणद्वयीव कान्तिं समाश्रयसि काञ्चन पादुके त्वम्। निर्मृष्टगात्ररुचिरामणिपादुके त्वं स्नातानुलेपसुरभिर्नवमाल्यचित्रा। निर्मृष्टगात्ररुचिरामणिपादुके त्वं स्नातानुलेपसुरभिर्नवमाल्यचित्रा। निर्मृष्टगात्ररुचिरामणिपादुके त्वं स्नातानुलेपसुरभिर्नवमाल्यचित्रा। प्राप्ते विहारसमये भजसे मुरारेः पादारविन्दपरिभोगमनन्यलभ्यम्। प्राप्ते विहारसमये भजसे मुरारेः पादारविन्दपरिभोगमनन्यलभ्यम्। प्राप्ते विहारसमये भजसे मुरारेः पादारविन्दपरिभोगमनन्यलभ्यम्। नादे पदावनि तथा तव सन्निवेशे निर्वेशनक्रममसह्यमपाचिकीर्षुः। नादे पदावनि तथा तव सन्निवेशे निर्वेशनक्रममसह्यमपाचिकीर्षुः। नादे पदावनि तथा तव सन्निवेशे निर्वेशनक्रमसह्यमपाचिकीर्षम्। निर्वेशनं क्रममसह्यमपाचिकीर्षुः। निर्वेशनक्रममसह्यमपाचिकीर्षुः। निर्वेशनक्रममसह्यमपाचिकीर्षुः। असह्यमपाचिकीर्षुः। असह्यमपाचिकीर्षुः। निर्वेशनक्रमपसह्यमपाचिकीर्षुः। यैरेव लोचनशतैरभिवीक्षते त्वां तैरेव पन्नगपतिस्तुतिमान् बभूव। यैरेव लोचनशतैरभिवीक्षते त्वाम् तैरेव पन्नगपथिश्रुतिमान् बभूव। यैरेव लोचनशतैरभिवीक्षते त्वाम् तैरेव पन्नगपथिश्रुतिमान् बभूव। आदावनि स्फुटमयूखसहस्रदृश्या विष्णुः पदेन भवती विहितप्रचारा। पादावनिस्फुटमयूखसहस्रदृश्य विष्णुः पदेन भवती विहितप्रचारा। पादावनिस्फुटमयूखसहस्रदृश्य विष्णुः पदेन भवती विहितप्रचारा। त्वद्भक्तियन्त्रितजनप्रथमस्य शम्भोः वैकर्तनीमनुकरोति विहारमूर्तिम्। त्वद्भक्तियन्त्रितजनप्रथमस्य शम्भोः वैकर्तनीम् अनुकरोति विहारमूर्तिम्। त्वद्भक्तियन्त्रितजनप्रथमस्य शम्भोः वैकर्तनीम् अनुकरोति विहारमूर्तिम्। विहारमूर्तिम्। 858 राज्ये वनेपि वनेपि रघुवीरपदोचितायाः संस्मृत्य गौतमवधू परिरक्षणं ते। राज्ये वनेपि रघुवीरपदोचितायाः संस्मृत्य गौतमवधू परिरक्षणं ते। राज्ये वनेपि रघुवीरपदोचितायाः संस्मृत्य गौतमवधू परिरक्षणं ते। मन्ये समाहितधियो मणिपादुके त्वां मूर्ध्ना भजन्त्यनुदिनं मुनिधर्मदाराः। मन्ये समाहितधियो मणिपादुके त्वां मूर्ध्ना भजन्त्यनुदिनं मुनिधर्मदाराः। मन्ये समाहितधियो मणिपादुके त्वां मूर्ध्ना भजन्त्यनुदिनं मुनिधर्मदाराः। दाराः ಅಂದ್ರೇನು? ಮುನಿಧರ್ಮದಾರಾಹ ಧರಿಸುವುದು. ಧರ್ಮಧಾರಾಹ ಧಾರ ಧರಿಸು. ಏನನ್ನ? ಧರಿಸುವುದು. ವರಿಸೋದಲ್ಲ, ಧಾರ ಅಂದ್ರೆ ಪತ್ನಿ ಹೆಸರು. ಓ ಪತ್ನಿ. ತ್ಯಕ್ತ್ವಾ ಪುತ್ರ ಧಾರಾನ್ ವಿಭೀಷಣ ಹೇಳ್ದ. ತ್ಯಕ್ತ್ವಾ ಪುತ್ರ ಧಾರಾನೆ ಅಲ್ಲಿ ರಾಮಸ್ಯ ಶರಣಂ ಧಾರಾ ಪತ್ನಿ. ಪತ್ನಿ. ಮುನಿ ಧರ್ಮಧಾರ ಅಂದ್ರೆ ಮುನಿಯ ಧರ್ಮ ಪತ್ನಿಗಳು, ಮುನಿವರರ ಧರ್ಮ ಪತ್ನಿಯರು ಅನೇಕರು ಇದ್ರಲ್ಲಿ. ಇವರು ಗೌತಮ ಪತ್ನಿಯಾದ ಅಹಲ್ಯೆಯನ್ನು ರಕ್ಷಿಸಿದ್ದನ್ನ ನೆನೆದು ಮುನಿವರರ ಧರ್ಮ ಪತ್ನಿಗಳು ಸಮಾಹಿತ ಚಿತ್ತವಾಗಿ ನಿನ್ನನ್ನ ತಲೆವಾಗಿ ಸೇವಿಸ್ತಾರೆ ಅಂತ ನಾನು ತಿಳಿತೇನೆ. ಪಾದುಕೆಯ ಹಿರಿಮೆ. ತ್ವಾಮಾಶ್ರಿತೋ ಮಣಿಮಯೂಖ ಸಹಸ್ರದೃಶ್ಯಾಂ त्वच्छिञ्जितेन सह रङ्गपतिः समुद्यन्। त्वामाश्रितो मणिमयूखसहस्रदृश्यां त्वच्छिञ्जितेन सह रङ्गपतिः समुद्यन्। त्वामाश्रितो मणिमयूखसहस्रदृश्यां त्वच्छिञ्जितेन सह रङ्गपतिः समुद्यन्। आशङ्क्यते सुमतिभिर्मणिपादरक्षे विद्यासकः सविभृमण्डलमध्यवर्ती। आशङ्क्यते सुमतिभिर्मणिपादरक्षे विद्यासखः सवितृमण्डलमध्यवर्ती। आशङ्क्यते सुमतिभिर्मणिपादरक्षे विद्यासखः सवितृमण्डलमध्यवर्ती। रत्नाश्रितैर्हरिपदं मणिपादुके त्वं स्पृष्ट्वा करैस्तुतिरसायनमञ्जुनाद। रत्नाश्रितैर्हरिपदं मणिपादुके त्वं स्पृष्ट्वा करैस्तुतिरसायनमञ्जुनाद। रत्नाश्रितैर्हरिपदं मणिपादुके त्वं स्पृष्ट्वा करैस्तुतिरसायनमञ्जुनाद। तत्त्वं तदेतदिति बोधयसीव सम्यक् वेदान्ततारितवतो विविधान् कुदृष्टीन्। तत्त्वं तदेतदिति बोधयसीव सम्यक् वेदान् प्रतारितवतो विविधान् कुदृष्टीन्। तत्त्वं तदेतदिति बोधयसीव सम्यक् वेदान् प्रतारितवतो विविधान् कुदृष्टीन्। आनन्दसू प्रणयिनामनघ प्रसाद रङ्गाधिराज पदरक्तिनि रत्नभासो। आनन्दसो प्रणीनाम् अनघप्रसाद रङ्गादिराजपदरक्षिणि रत्नभास। आनन्दसो प्रणीनाम् अनघप्रसाद रङ्गादिराजपदरक्षिणि रत्नभास। न्यस्ते मुहुर्निजभरे स्थिरतां भजन्त्याः वर्णां शुकं विदरसीव वसुन्धरायाः। न्यस्ते मुहुर्निजभरे स्थिरतां भजन्त्याः वर्णां शुकं वितरसीव वसुन्धरायाः। न्यस्ते मुहुर्निजभरे स्थिरतां भजन्त्याः वर्णां शुकं वितरसीव वसुन्धरायाः। त्वं चित्रभानुरसिरत्नविशेषयोगात् भूम्ना निजेन परिपुष्यसि पावकत्वम्। त्वं चित्रभानुरसिरत्नविशेषयोगात् भूम्ना निजेन परिपुष्यसि पावकत्वम्। त्वं चित्रभानुरसिरत्नविशेषयोगात् भूम्ना निजेन परिपुष्यसि पावकत्वम्। स्वेनैव शौरिचरणअवनिचन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः। स्वेनैव शौरिचरणावनिचन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः। स्वेनैव शौरिचरणावनिचन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः। प्रौढप्रबालरुचिरा भुवनैकवन्द्या रङ्गादिराजचरणावनि रम्यचन्द्रा। प्रौढप्रबालरुचिरा भुवनैकवन्द्या रङ्गादिराजचरणावनि रम्यचन्द्रा। प्रौढप्रबालरुचिरा भुवनैकवन्द्या रङ्गादिराजचरणावनि रम्यचन्द्रा। सम्भिन्नमौक्तिकरुचिः सततं प्रजानाम् आपात्ययं दिशसि तारकितेव सन्ध्या। सम्भिन्नमौक्तिकरुचिः सततं प्रजानाम् आपात्ययं दिशसि तारकितेव सन्ध्या। सम्भिन्नमौक्तिकरुचिः सततं प्रजानाम् आपात्ययं दिशसि तारकितेव सन्ध्या। रङ्गेश्वरस्य पुरतो मुनिपादुके त्वं रत्नांशुभिर्विकिरसि स्फुटभक्तिबन्धवा। रङ्गेश्वरस्य पुरतो मणिपादुके त्वं रत्नांशुभिर्विकिरसि स्फुटभक्तिबन्धा। रङ्गेश्वरस्य पुरतो मणिपादुके त्वं रत्नांशुभिर्विकिरसि स्फुटभक्तिबन्धा। पादौ विहारयितुमद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम्। पादौ विहारयितुमद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम्। पादौ विहारयितुमद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम्। आसन्नवृत्तिरवरोधगृहेषु शौरेः आपादयस्यनुपदं वरवर्णिनीनाम्। आसन्नवृत्तिरवरोधगृहेषु शौरेः आपादयस्यनुपदं वरवर्णिनीनाम्। आसन्नवृत्तिरवरोधगृहेषु शौरेः आपादयस्यनुपदं वरवर्णिनीनाम्। आलग्नरत्नकिरणमणिपादुके त्वं मञ्जुस्वना मदनबाणनिघर्षशङ्काम्। आलग्नरत्नकिरणामणिपादुके त्वं मञ्जस्वना मदनबाणनिघर्षशङ्काम्। आलग्नरत्नकिरणामणिपादुके त्वं मञ्जुस्वना मदनबाणनिघर्षशङ्काम्। पर्याप्तमौक्तिकनखा स्फुटपद्मरागा रेखाविशेषरुचिरा ललितप्रचारा। पर्याप्तमौक्तिकनखा स्फुटपद्मरागा रेखाविशेषरुचिता ललितप्रचारा। पर्याप्तमौक्तिकनखा स्फुटपद्मरागा रेखाविशेषरुचिरा ललितप्रचारा। रङ्गाधिराजपदयोर्मणिपादुके त्वं ಸಾಯುಜ್ಯಮಾಶ್ರಿತವತೀವ ಸಮಸ್ತವಂದ್ಯ. ಭೃಂಗಾಧಿರಾಜಪದಯೋರ್ಮಣಿಪಾದುಕೆ ತ್ವಂ ಸಾಯುಜ್ಯಮಾಶ್ರಿತವತೀವ ಸಮಸ್ತವಂದ್ಯ. ರಂಗಾಧಿರಾಜಪದಯೋರ್ಮಣಿಪಾದುಕೆ ತ್ವಂ ಸಾಯುಜ್ಯಮಾಶ್ರಿತವತೀವ ಸಮಸ್ತವಂದ್ಯ. ಪ್ರಾಪ್ತಾಭಿಷೇಕಮಣಿಪಾದುಕೆ ತ್ವಂ ಪ್ರದೀಪ್ತರತ್ನ ರಘುರಾಜಧಾನ್ಯೋಃ. ಪ್ರಾಪ್ತಾಭಿಷೇಕಮಣಿಪಾದುಕೆ ತ್ವಂ ಪ್ರದೀಪ್ತರತ್ನ ರಘುರಾಜಧಾನ್ಯಾಃ. ಪ್ರಾಪ್ತಾಭಿಷೇಕಮಣಿಪಾದುಕೆ ತ್ವಂ ಪ್ರದೀಪ್ತರತ್ನ ರಘುರಾಜಧಾನ್ಯಾಃ. ಪ್ರದಕ್ಷಿಣ ಪ್ರಕ್ರಮಣಾದಕಾರ್ಷೀಃ ಪ್ರಾಕಾರಮಾಗ್ನೇಯಮಿವ ಪ್ರಭಾಭಿಃ. ಪ್ರದಕ್ಷಿಣ ಪ್ರಕ್ರಮಣಾಗ್ರಕಾರ್ಷೀಃ ಪ್ರಾಕಾರಮಾಗ್ನೇಯಮಿವ ಪ್ರಭಾಭಿಃ. ಪ್ರದಕ್ಷಿಣ ಪ್ರಕ್ರಮಣಾದಕಾರ್ಷೀಃ ಪ್ರಾಕಾರಮಾಗ್ನೇಯಮಿವ ಪ್ರಭಾಭಿಃ. ರತ್ನೋಸನೆ ರಾಘವ ಪಾದರಕ್ಷೆ ಪ್ರದೀಪ್ಯಮಾನಾಸ್ತವ ಪದ್ಮರಾಗಾಃ. ರತ್ನಾಸನೆ ರಾಘವ ಪಾದರಕ್ಷೆ ಪ್ರದೀಪ್ಯಮಾನಾಸ್ತವ ಪದ್ಮರಾಗಾಃ. ರತ್ನಾಸನೆ ರಾಘವ ಪಾದರಕ್ಷೆ ಪ್ರದೀಪ್ಯಮಾನಾಸ್ತವ ಪದ್ಮರಾಗಾಃ. ಪ್ರಾಯೋ ನರೇಂದ್ರಾನ್ ಭರತಸ್ಯ ಜೇತುಃ ಪ್ರತಾಪವಹ್ನೇರಭವನ್ ಪ್ರರೋಹಾಃ. ಪ್ರಾಯೋ ನರೇಂದ್ರಾನ್ ಭರತಸ್ಯ ಜೇತುಃ ಪ್ರತಾಪವಹ್ನೇರಭವನ್ ಪ್ರರೋಹಾಃ. ಪ್ರಾಯೋ ನರೇಂದ್ರಾನ್ ಭರತಸ್ಯ ಜೇತುಃ ಪ್ರತಾಪವಹ್ನೇರಭವನ್ ಪ್ರರೋಹಾಃ. ಶುಭ ಪ್ರಣಾಮಃ ಭವತಿ ಸುಧೀನಾಂ ಕಂಠೇಷು ವೈಕುಂಠಪತಿಂ ವರಾಣಾಂ. ಶುಭ ಪ್ರಣಾದ ಭವತಿ ಶ್ರುತೀನಾಂ ಕಂಠೇಷು ವೈಕುಂಠಪತಿಂ ವರಾಣಾಂ. ಶುಭ ಪ್ರಣಾದ ಭವತಿ ಶ್ರುತೀನಾಂ ಕಂಠೇಷು ವೈಕುಂಠಪತಿಂ ವರಾಣಾಂ. ಪದ್ಮಸಿ ನೂನಂ ಮಣಿಪಾದರಕ್ಷೆ ಮಾಂಗಲ್ಯಸೂತ್ರಂ ಮಣಿರಶ್ಮಿಜಾಲೈಃ. ಬದ್ಧಾಸಿ ನೂನಂ ಮಣಿಪಾದರಕ್ಷೆ ಮಾಂಗಲ್ಯಸೂತ್ರಂ ಮಣಿರಶ್ಮಿಜಾಲೈಃ. ಬದ್ಧಾಸಿ ನೂನಂ ಮಣಿಪಾದರಕ್ಷೆ ಮಾಂಗಲ್ಯಸೂತ್ರಂ ಮಣಿರಶ್ಮಿಜಾಲೈಃ. 869ನೇ ಶ್ಲೋಕ. ಇದನ್ನ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಸಮಯದಲ್ಲಿ ಹೇಳಬೇಕು. ಹೌದು. ಇದು ಶುಭ ಪ್ರಣಾದ ಭವತಿ ಶ್ರುತೀನಾಂ ವಿಚಿತ್ರವರ್ಣ ಶ್ರುತಿರಮ್ಯ ಶಬ್ದ ನಿಶಮ್ಯ ಸೇನಾಕ ಸದಾಂ ಶಿರೋಭಿಃ. ವಿಚಿತ್ರವರ್ಣ ಶ್ರುತಿರಮ್ಯ ಶಬ್ದ ನಿಷೇವ್ಯ ಸೇನಾಕ ಸದಾಂ ಶಿರೋಭಿಃ. ವಿಚಿತ್ರವರ್ಣ ಶ್ರುತಿರಮ್ಯ ಶಬ್ದ ನಿಷೇವ್ಯ ಸೇನಾಕ ಸದಾಂ ಶಿರೋಭಿಃ. ಮಧುದ್ವಿಷಸ್ತ್ವಂ ಮಣಿಪಾದರಕ್ಷೆ ಶ್ರೇಯಸ್ಕರಿ ಶಾಸನ ಪತ್ರಿಕೇವ. ಮಧುದ್ವಿಷಸ್ತ್ವಂ ಮಣಿಪಾದರಕ್ಷೆ ಶ್ರೇಯಸ್ಕರಿ ಶಾಸನ ಪತ್ರಿಕೇವ. ಮಧುದ್ವಿಷಸ್ತ್ವಂ ಮಣಿಪಾದರಕ್ಷೆ ಶ್ರೇಯಸ್ಕರಿ ಶಾಸನ ಪತ್ರಿಕೇವ. ಇಲ್ಲಿಗೆ 870 ಶ್ಲೋಕಗಳಾಯ್ತು. ಮುಂದಕ್ಕೆ ಹಾಫ್ ಸೆಂಟೆನ್ಸ್ 30 ಶ್ಲೋಕಗಳು. ಸ್ಥಿರಾ ಸ್ವಭಾವಾನ್ ಸ್ವಭಾವಾನ್ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಸ್ಥಿರಾ ಸ್ವಭಾವಾನ್ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಸ್ಥಿರಾ ಸ್ವಭಾವಾನ್ ಮಣಿಪಾದುಕೆ ತ್ವಂ. ಸರ್ವಂ ಸಹಾ ಸ್ವಾದು ಫಲಪ್ರಸೂತಿಃ. ಸರ್ವಂ ಸಹಾ ಸ್ವಾದು ಫಲಪ್ರಸೂತಿಃ. ಸರ್ವಂ ಸಹಾ ಸ್ವಾದು ಫಲಪ್ರಸೂತಿಃ. ಪೃಥ್ವೀವ ಪದ್ಭ್ಯಾಂ ಪರಮಸ್ಯ ಪುಂಸಃ. ಪೃಥ್ವೀವ ಪದ್ಭ್ಯಾಂ ಪರಮಸ್ಯ ಪುಂಸಃ. ಪೃಥ್ವೀವ ಪದ್ಭ್ಯಾಂ ಪರಮಸ್ಯ ಪುಂಸಃ. ಸಂಸೃಜ್ಯಸೆ ದೇವಿ ವಿಭಜ್ಯಸೆ ಚ. ಸಂಸೃಜ್ಯಸೆ ದೇವಿ ವಿಭಜ್ಯಸೆ ಚ. ಸಂಸೃಜ್ಯಸೆ ದೇವಿ ವಿಭಜ್ಯಸೆ ಚ. ಪಶ್ಯಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೆ. ಪಶ್ಯಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೆ. ಪಶ್ಯಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೆ. ಪೂಜಾಸುತೆ ಸಂಹಿತ ಪುಷ್ಪಜಾಲಾಂ. ಪೂಜಾಸುತೆ ಸಂಹಿತ ಪುಷ್ಪಜಾಲಾಂ. पूजासु ते संहित पुष्पजालाम्। मृगीदृशो वासवरत्नरेखाम्। मृगीदृशो वासवरत्नरेखाम्। मृगीदृशो वासवरत्नरेखाम्। चित्रपुङ्खामिव मन्मथज्याम्। सुचित्रपङ्खामिव मन्मथज्याम्। सचित्रपङ्खामिव मन्मथज्याम्। करैरुदग्रैः स्फुरतां मणीनाम्। करैरुदग्रैः स्फुरतां मणीनाम्। करैरुदग्रैः स्फुरतां मणीनाम्। मञ्जुस्वना माधव पादुके त्वम्। मञ्जुस्वना माधव पादुके त्वम्। मञ्जुस्वना माधव पादुके त्वम्। अनुपदेशे कनकापगायाः। अनुपदेशे कनकापगायाः। अनुपदेशे कनकापगायाः। कले प्रवेशं प्रतिषेधसीव। कले प्रवेशं प्रतिषेधसीव। कले प्रवेशं प्रतिषेधसीव। आक्रान्तवेधिर्भवति तदानीम्। आक्रान्तवेधिर्भवति तदानीम्। आक्रान्तवेधिर्भवति तदानीम्। अदर्शि मुक्तान्वितशोणरत्ना। अदर्शि मुक्तान्वितशोणरत्ना। अदर्शि मुक्तान्वितशोणरत्ना। करग्रहार्थं भरतेन भूम्याः। करग्रहार्थं भरतेन भूम्याः। करग्रहार्थं भरतेन भूम्याः। लाजोत्करैर्वह्निशिखेव कीर्णा। लाजोत्करैर्वह्निशिखेव कीर्णा। लाजोत्करैर्वह्निशिखेव कीर्णा। पत्रलामणिगणैर्हिरण्मयी। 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 भासि रङ्गपतिरत्नपादुके। भासि रङ्गपतिरत्नपादुके। भासि रङ्गपतिरत्नपादुके। केलिमण्डपगतागतोचिता। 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 भूमिकेव गरुडेन कल्पिता। भूमिकेव गरुडेन कल्पिता। भूमिकेव गरुडेन कल्पिता। उन्नतं बलिविरोधिनस्तदा। उन्नतं बलविरोधिनस्तदा। उन्नतं बलिविरोधिनस्तदा। पादुके पदसरोजमाश्रिता। पादुके पदसरोजमाश्रिता। पादुके पदसरोजमाश्रिता। मौक्तिकस्तबकमध्यसंमितम्। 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 व्योमषट्पदतुलामलम्भयः। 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 कोमलाङ्गुलिनिवेशयन्त्रिका। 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 न्यस्तमौक्तिकमयूखदन्तुरा। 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 मङ्गलानि वमसीव देहिनाम्। मङ्गलानि वमसीव देहिनाम्। मङ्गलानि वमसीव देहिनाम्। रङ्गराजमणिपादुके स्वयं। रङ्गराजमणिपादुके स्वयं। रङ्गराजमणिपादुके स्वयं। रङ्गराज पङ्कजा सहचरस्य रङ्गिणः। पङ्कजा सहचरस्य रङ्गिणः। पङ्कजा सहचरस्य रङ्गिणः। पादुके निजपदादनन्तरम्। पादुके निजपदादनन्तरम्। पादुके निजपदादनन्तरम्। न्यस्यतस्त्वयि जगन्ति जायते। न्यस्यतस्त्वयि जगन्ति जायते। न्यस्यतस्त्वयि जगन्ति जायते। नागभोगशयनं निरङ्कुशम्। नागभोगशयनं निरङ्कुशम्। नागभोगशयनं निरङ्कुशम्। मादयन्ति मधुवैरि पादुके। साधयन्ति मधुवैरि पादुके। साधयन्ति मधुवैरि पादुके। साधवः स्थिरमुपायमुत्तमम्। साधवस्थिरमुपायमुत्तमम्। साधवस्थिरमुपायमुत्तमम्। तत्प्रवृत्ति त्वत्प्रवृत्ति विनिवर्तनोचितः। त्वत्प्रवृत्ति विनिवर्तनोचित। त्वत्प्रवृत्ति विनिवर्तनोचित। स्वप्रवृत्ति विनिवर्तनान्वितम्। स्वप्रवृत्ति विनिवर्तनान्वितम्। स्वप्रवृत्ति विनिवर्तनान्वितम्। नन्दसूनु पदपद्ममिन्दिरा। नन्दसूनु पदपद्ममिन्दिरा। नन्दसूनु पदपद्ममिन्दिरा। पाणिपल्लव निपीडनासहम्। पाणिपल्लव निपीडनासहम्। पाणिपल्लव निपीडनासहम्। पादुके तव बलेन पर्यभूते। पादुके तव बलेन पर्यभूत्। पादुके तव बलेन पर्यभूत्। ऊष्मलामुरगमौलिशर्करा। ऊष्मलामुरगमौलिशर्कराम्। ऊष्मलामुरगमौलिशर्कराम्। मणिनिकरसमर्थैः सर्ववर्णामयूखैः। मणिनिकरसमुत्थैः सर्ववर्णामयूखैः। मणिनिकरसमुत्थैः सर्ववर्णामयूखैः। प्रकटितशुभनादा पादुके रङ्गभर्तुः। प्रकटितशुभनादा पादुके रङ्गभर्तुः। प्रकटितशुभनादा पादुके रङ्गभर्तुः। निखिलनिगमसूते ब्रह्मणस्तत्सनाथाम्। निखिलनिगमसूते ब्रह्मणस्तत्सनाथाम्। निखिलनिगमसूते ब्रह्मणस्तत्सनाथाम्। अवगमयसि हृद्यामर्धमात्रां चतुर्थीम्। अवगमयसि हृद्यामर्धमात्रां चतुर्थीम्। अवगमयसि हृद्यामर्धमात्रां चतुर्थीम्। श्रुतिविषयगुणात्वं पादुके दैत्यहन्तः हन्तुः। श्रुतिविषयगुणात्वं पादुके दैत्यहन्तुः। श्रुतिविषयगुणात्वं पादुके दैत्यहन्तुः। सततगतिमनोज्ञा स्वेन धाम्ना ज्वलन्ति। सततगतिमनोज्ञा स्वेन धाम्ना ज्वलन्ति। सततगतिमनोज्ञा स्वेन धाम्ना ज्वलन्ति। जनितभुवनवृद्धिर्दृश्यसे स्थैर्ययुक्ता। जनितभुवनवृद्धिर्दृश्यसे स्थैर्ययुक्ता। जनितभुवनवृद्धिर्दृश्यसे स्थैर्ययुक्ता। विधृतनिखिलभूता वैजयन्ती वमाला। विधृतनिखिलभूता वैजयन्ती वमाला। विधृतनिखिलभूता वैजयन्ती वमाला। रघुपतिपदसङ्गात् राज्यखेदं त्यजन्ती। रघुपतिपदसङ्गात् राजखेदं त्यजन्ती। रघुपतिपदसङ्गात् राज्यखेदं त्यजन्ती। पुनरपि भवती स्वान् दर्शयन्ती विहारान्। पुनरपि भवती स्वान् दर्शयन्ती विहारान्। पुनरपि भवती स्वान् दर्शयन्ती विहारान्। अभिसमधितवृद्धिं हर्षकोलाहलानाम्। अभिसमधितरुद्धिं हर्षकोलाहलानाम्। अभिसमधितरुद्धिं हर्षकोलाहलानाम्। जनपदजनितानां ज्यायसा शिञ्जितेन। जनपदजनितानां ज्यायसा शिञ्जितेन। जनपदजनितानां ज्यायसा शिञ्जितेन। परिचरणमुपघ्नं पादुके संश्रितायाम्। हरिचरणमुपघ्नं पादुके संश्रितायाम्। हरिचरणमुपघ्नं पादुके संश्रितायाम्। अधिगत बहुशाखं वैभवं दर्शयन्त्याम्। अधिगतबहुशाखं वैभवं दर्शयन्त्याम्। अधिगतबहुशाखं वैभवं दर्शयन्त्याम्। अभजत विधिहस्तन्यस्तधर्मद्रवायाम्। अभजत विधिहस्तन्यस्तधर्मप्रवायाम्। अभजत विधिहस्तन्यस्तधर्मप्रवायाम्। त्वयि मुकुल समृद्धिं मौक्तिकश्रीस्तदानीम्। त्वयि मुकुल समृद्धिं मौक्तिकश्रीस्तदानीम्। त्वयि मुकुल समृद्धिं मौक्तिकश्रीस्तदानीम्। कनकरुचिरकान्तिः कल्पिता शोकभारा। कनकरुचिरकान्तिः कल्पिता शोकभारा। कनकरुचिरकान्तिः कल्पिता शोकभारा। कृतपदकमलक्ष्मी क्रीडता माधवेन। कृतपदकमलश्री क्रीडता माधवेन। कृतपदकमलश्री क्रीडता माधवेन। दिशि दिशि सुमनोभिर्दर्शनीयानुभावा। दिशि दिशि सुमनोभिर्दर्शनीयानुभावा। दिशि दिशि सुमनोभिर्दर्शनीयानुभावा। दर्शनीयानुभावा। सुरभिसमयलक्ष्मीं पादुके पुष्यसि त्वम्। सुरभिसमयलक्ष्मीं पादुके पुष्यसि त्वम्। सुरभिसमयलक्ष्मीं पादुके पुष्यसि त्वम्। प्रणिहितपदपद्मा पादुके रङ्गभर्तुः। प्रणिहितपदपद्मा पादुके रङ्गभर्तुः। प्रणिहितपदपद्मा पादुके रङ्गभर्तुः। शुभतरगतिहेतुश्चारुमुक्तापवाला। शुभतरगतिहेतुश्चारुमुक्ताप्रवाला। शुभतरगतिहेतुश्चारुमुक्ताप्रवाला। स्थिरपरिणतरागा शुद्धबोधानुबद्धाम्। स्थिरपरिणतरागां शुद्धबोधानुबद्धाम्। स्थिरपरिणतरागां शुद्धबोधानुबद्धाम्। स्वजनयसि मुनीनां त्वन्मयीं चित्तवृत्तिम्। स्वजनयसि मुनीनां त्वन्मयीं चित्तवृत्तिम्। स्वजनयसि मुनीनां त्वन्मयीं चित्तवृत्तिम्। विरचितनवभागा रत्नभेदैर्विचित्रैः। विरचितनवभागा रत्नभेदैर्विचित्रैः। विरचितनवभागा रत्नभेदैर्विचित्रैः। विविधविततरेखा व्यक्तसीमा विभागा। विविधविततरेखा व्यक्तसीमा विभागा। विविधविततरेखा व्यक्तसीमा विभागा। सीमा विभागा। हरिचरण सरोजं प्रेप्सताम् अर्चनीयम्। हरिचरण सरोजं प्रेप्सतामर्चनीयम्। हरिचरण सरोजं प्रेप्सतामर्चनीयम्। प्रथयसि नवनाभं मण्डलं पादुके त्वम्। प्रथयसि नवनाभं मण्डलं पादुके त्वम्। प्रथयसि नवनाभं मण्डलं पादुके त्वम्। परिणतगुणजाला पङ्क्तिभिर्मौक्तिकानाम्। परिणतगुणजाला पङ्क्तिभिर्मौक्तिकानाम्। परिणतगुणजाला पङ्क्तिभिर्मौक्तिकानाम्। बहुविधमणिरश्मिग्रन्थिबन्धाभिरामा। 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 रघुपतिपदरक्षे राजवाक्यस्य कुम्भे। रघुपतिपदरक्षे राजवाह्यस्य कुम्भे। रघुपतिपदरक्षे राजवाह्यस्य कुम्भे। कलितरुचिरभूस्त्वं कापि नक्षत्रमाला। कलितरुचिरभूस्त्वं कापि नक्षत्रमाला। कलितरुचिरभूस्त्वं कापि नक्षत्रमाला। चरितनिखिलवृत्तिश्चारुपद्मासनस्था। चरितनिखिलवृत्तिश्चारुपद्मासनस्था। चरितनिखिलरुद्धिश्चारु पद्मासनस्था। ಗುಣನಿಬಿಡಿತ ಮುಕ್ತ ಪಂಕ್ತಿ ಬದ್ಧಾಕ್ಷಮಾಲ। ಗುಣನಿಬಿಡಿತ ಮುಕ್ತಾ ಪಂಕ್ತಿಬದ್ಧಾಕ್ಷಮಾಲ। ಗುಣನಿಬಿಡಿತ ಮುಕ್ತಾ ಪಂಕ್ತಿಬದ್ಧಾಕ್ಷಮಾಲ। ಸವಿಧಮಧಿ ವಸಂತಿ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ। ಸವಿಧಮಧಿ ವಸಂತಿ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ। ಸವಿಧಮಧಿ ವಸಂತಿ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ। ಚರಣಕಮಲಮಂತರ್ಬಿಂಬಿತಂ ಧ್ಯಾಯಸೀವ। ಚರಣಕಮಲಮಂತರ್ಬಿಂಬಿತಂ ಧ್ಯಾಯಸೀವ। ಚರಣಕಮಲಮಂತರ್ಬಿಂಬಿತಂ ಧ್ಯಾಯಸೀವ। ಅನುಪದಿ ಪರಿರಕ್ಷನ್ ಏಕಪುತ್ರಾಭಿಮಾನಾತ್। ಅನುಪದಿ ಪರಿರಕ್ಷನ್ ಏಕಪುತ್ರಾಭಿಮಾನಾತ್। ಅನುಪದಿ ಪರಿರಕ್ಷನ್ ಏಕಪುತ್ರಾಭಿಮಾನಾತ್। ಭುವನಮಿದಮಶೇಷಂ ಪಾದುಕೆ ರಂಗನಾಥಃ। ಭುವನಮಿದಮಶೇಷಂ ಪಾದುಕೆ ರಂಗನಾಥಃ। ಭುವನಮಿದಮಶೇಷಂ ಪಾದುಕೆ ರಂಗನಾಥಃ। ನಿಜಪದ ನಿಹಿತಾಯಾಂ ದೇವಿ ತಿಷ್ಠನ್ ವ್ರಜನ್ ವಾ। ನಿಜಪದ ನಿಹಿತಾಯಾಂ ದೇವಿ ತಿಷ್ಠನ್ ವ್ರಜನ್ ವಾ। ನಿಜಪದ ನಿಹಿತಾಯಾಂ ದೇವಿ ತಿಷ್ಠನ್ ವ್ರಜನ್ ವಾ। ವೈ ನಿಹಿತ ಭರೋ ಭೂತ್ ಕಿಂ ಪುನಃ ಸ್ವಾಪಮೃಚ್ಛನ್। त्वयि निहित भरोतु भूत् किं पुनः स्वापमृच्छन्। त्वयि निहित भरो भूत् किं पुनः स्वापमृच्छन्। ತ್ವರಿತಮುಪಗತಾನಾಂ ಶ್ರೀಮತೋ ರಂಗಭರ್ತುಃ। त्वरितमुपगतानां श्रीमतो रङ्गभर्तुः। त्वरितमुपगतानां श्रीमतो रङ्गभर्तुः। ರೂಪಹಿತಪದಸ್ಯ ಸ್ವೈರಯಾತ್ರೋತ್ಸವೇಷು। त्वदुपहितपदस्य स्वैरयात्रोत्सवेषु। त्वदुपहितपदस्य स्वैरयात्रोत्सवेषु। ಮುಖರಯತಿ ದಿಗಂತಾನ್ ಮುಖ್ಯತಾಂ ತ್ವತ್ಪ್ರಶಸ್ತೌ। मुखरयति दिगन्तान् मुह्यतां त्वत्प्रशस्तौ। मुखरयति दिगन्तान् मुह्यतां त्वत्प्रशस्तौ। ವಿಹಿತಕುಸುಮವೃಷ್ಟಿರ್ವ್ಯಾಮಘೋಷೀ ಸುರಾಣಾಂ। विहितकुसमरुष्ठिं व्यावघोषी सुराणां। विहितकुसमरुष्ठिं व्यावघोषी सुराणां। ಮನಸಿ ನಿಯಮಯುಕ್ತೆ ವರ್ತಮಾನ ಮುನೀನಾಂ। मनसि नियमयुक्ते वर्तमाना मुनीनां। मनसि नियमयुक्ते वर्तमाना मुनीनां। ಯದಿ ಪದಮುಪಯಾಂತಿ ಭಾವನೀಯಕ್ರಮತ್ವಂ। प्रतिपदमुपयान्ति भावनीयक्रमत्वम्। प्रतिपदमुपयान्ति भावनीयक्रमत्वम्। ಶ್ರುತಿರಿವ ನಿಜಶಬ್ದೈಃ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ। श्रुतिरिव निजशब्दैः पादुके रङ्गभर्तुः। श्रुतिरिव निजशब्दैर्पादुके रङ्गभर्तुः। ಪದಮನಿತರಗಮ್ಯಂ ವ್ಯಂಕ್ತುಮರ್ಹಾ ತ್ವಮೇವ। पदमुनिरतगम्यं व्यङ्क्तुमर्हा त्वमेव। पदमनितरगम्यं व्यक्तुमर्हा त्वमेव। ವ್ಯಂಕ್ತುಮರ್ಹಾ ತ್ವಮೇವ। व्यङ्क्तुमर्हा त्वमेव। व्यङ्क्तुमर्हा त्वमेव। ಅವಿಕಲ ನಿಜ ಚಂದ್ರಾಲೋಕ ಸಂದರ್ಶನೀಯ। अविकलनिजचन्द्रालोकसन्धर्शनीय। अविकलनिजचन्द्रालोकसन्धर्शनीय। प्रतिकलमुपभोग्य पादुके ರಂಗಭರ್ತುಃ। प्रतिकलमुपभोग्य पादुके रङ्गभर्तुः। प्रतिकलमुपभोग्य पादुके रङ्गभर्तुः। ಮುಕುಲಯಿತುಮಶೇಷಂ ಮೌಕ್ತಿಕಜ್ಯೋತ್ಸ್ನಯಾನಃ। मुकुलयितुमशेषं मौक्तिकज्योत्स्नयानः। मुकुलयितुमशेषं मौक्तिकज्योत्स्नयानः। ಪ್ರಭವಸಿ ತಿಮಿರೌಘಂ ಪೌರ್ಣಮಾಸೀ ನಿಷೇವ। प्रभवसि तिमिरौघं पौर्णमासी निषेव। प्रभवसि तिमिरौघं पौर्णमासी निशेव। हंसश्रेणी परिचितगतिकारिणी कल्मषाणाम्। हंसश्रेणी परिचितगतिहारिणी कल्पषाणाम्। हंसश्रेणी परिचितगतिहारिणी कल्मषाणाम्। मौलौ शम्भो स्थितिमधिगता मुग्धचन्द्रानुबद्धा। मौलौ शम्भो स्थितिमधिगता मुग्धचन्द्रानुबद्धा। मौलौ शम्भो स्थितिमधिगता मुग्धचन्द्रानुबद्धा। राज्ञामेका रघुकुलभुवां सम्यगुत्तारिका त्वम्। राज्ञामेका रघुकुलभुवां सम्यगुत्तारिका त्वम्। राज्ञामेका रघुकुलभुवां सम्यगुत्तारिका त्वम्। काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव। काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव। काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव। स्वच्छाकारां श्रुतिसुरभिदां स्वादुभावोपपन्नां। स्वच्छाकारं श्रुतिसुरभितां स्वादुभावोपपन्नां। स्वच्छाकारं श्रुतिसुरभितां स्वादुभावोपपन्नां। मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः। मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः। मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः। शीतस्पर्शां समविनयिनीं गाहते मन्दमन्दम्। शीतस्पर्शां समविनयिनीं गाहते मन्दमन्दम्। शीतस्पर्शां समविनयिनीं गाहते मन्दमन्दम्। क्रीडालोलः कमलनिलया दत्तहस्तो युवा त्वम्। क्रीडालोलः कमलनिलया दत्तहस्तो युवा त्वाम्। क्रीडालोलः कमलनिलया दत्तहस्तो युवा त्वाम्। अभ्यस्यन्त्योः क्रममनुपमं रङ्गभर्तुर्विहारे। अभ्यस्यन्त्योः क्रममनुपमं रङ्गभर्तुर्विहारे। अभ्यस्यन्त्योः क्रममनुपमं रङ्गभर्तुर्विहारे। स्थाने स्थाने स्वरपरिणतिं लम्बितस्तदार्हम्। स्थाने स्थाने स्वरपरिणितं लम्बितस्तस्तदार्हाम्। स्थाने स्थाने स्वरपरिणितिं लम्बितस्तस्तदर्हाम्। अर्हाम् लम्बितस्तते अर्हाम् लम्बितस्तस्तदर्हाम्। पर्यायेण प्रहितपदयोः पादुके श्रुत्युदारः। पर्यायेण प्रहितपदयोः पादुके श्रुत्युदारः। पर्यायेण प्रहितपदयोः पादुके श्रुत्युदारः। शिञ्जानादस्फुरति युवयोः शृङ्खला बन्धरम्यः। शिञ्जानादस्फुरति युवयोः शृङ्खला बन्धरम्यः। शिञ्जानादस्फुरति युवयोः शृङ्खला बन्धरम्यः। आसन्नानां दिवसमपुनर्नक्तमापादयन्ति। आसन्नानां दिवसमपुनर्नक्तमापादयन्ति। आसन्नानां दिवसमपुनर्नक्तम् आपादयन्ति। दिवसमपुनर्नक्तमापादयन्ति। आसन्नानिन्दसवमपुनर्नक्तम् आपादयन्ति। आसन्नानां दिवसम् अपुनर्नक्तम् आपादयन्ति। ದಿವಸಮಪುನರ್ನಕ್ತಮಾಪಾದಯಂತಿ. ಮಾ ಅಪ ಎರಡನ್ನು ಸೇರಿಸ್ಬಿಡ್ಬೇಕಾಯ್ತು. ದಿವಸಮಪುನರ್ ಆಸನ್ನಾದಿ ವಸನಮಪುನರ್ನಕ್ತಂ ಆಪಾದಯಂತಿ. ಆಸನ್ನಾನಾಂ ದಿವಸಮಪುನರ್ನಕ್ತಂ ಆಪಾದಯಂತಿ. ಪುನರ್ನಕ್ತಂ ಆಪಾದಯಂತಿ. ಆಪಾದಯಂತಿ. ಪುನರ್ನಕ್ತಂ ಆಪಾದಯಂತಿ. ಸ್ಫೀತಾಲೋಕ ಮಣಿಭಿರವಿತಃ ಪ್ರಾಣಿನಾಮಸ್ತದೋಷ. ಸ್ಫೀತಾಲೋಕ ಮಣಿಭಿರಿಭಿತಃ ಪ್ರಾಣಿನಾಮಸ್ತದೋಷ. ಮಣಿಭಿರವಿತಃ ಪ್ರಾಣಿನಾಮಸ್ತದೋಷ. ಸ್ಫೀತಾಲೋಕ ಮಣಿಭಿರಭಿತಃ ಪ್ರಾಣಿನಾಮಸ್ತದೋಷ. ಸ್ಫೀತಾಲೋಕ ಮಣಿಭಿರಭಿತಃ ಪ್ರಾಣಿನಾಮಸ್ತದೋಷ. ಪ್ರಹ್ವೈರ್ಜುಷ್ಟಾ ವಿಭುತ ನಿವಹೈಃ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ. ಪ್ರಹ್ವೈರ್ಜುಷ್ಟಾ ವಿಭುವದನಿವಹೈ ಪಾದುಕೆ ನಿವಹೈರ್ ಪಾದುಕೆ ನಿವಹೈ ಪಾದುಕೆ ಆಪಃ ಪುನಂತ. ಪ್ರಹ್ವೈರ್ಜುಷ್ಟ್ವಾ ವಿಬುಧಹನಿವೈಃ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ. ಪ್ರಹ್ವೈರ್ಜುಷ್ಟಾ ವಿಭುವಧನಿವಹೈಃ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ. ಅಲ್ಲಿ ಪದ ಹಿಂದ್ ಮುಂದಾಗುತ್ತೆ. ವಿಭುಧ ನಿವಹೈ ಪಾದುಕೆ. ವಿಭುಧನಿವಹೈ. ವಿಭುಧನಿವಹೈ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ. ವಿಭುಧನಿವಹೈ ಪಾದುಕೆ ರಂಗಭರ್ತುಃ. ಪಾದಾಂಭೋಜೆ ದಿಶಸಿ ಭವತಿ ಪೂರ್ವಸಂಧ್ಯೇವ ಕಾಂತಿಂ. ಪಾದಾಂಭೋಜೆ ದಿಶತಿ ಭವತಿ ಪೂರ್ವಸಂಧ್ಯೇವ ಕಾಂತಿಂ. ಪಾದಾಂಭೋಜೆ ದಿಶತಿ ಭವತಿ ಪೂರ್ವಸಂಧ್ಯೇವ ಕಾಂತಿಂ. ರಮ್ಯಾಲೋಕಾ ಲಲಿತಗಮನ ಪದ್ಮರಾಗಾಧರೋಷ್ಠಿ. ರಮ್ಯಾಲೋಕಾ ಲಲಿತಗಮನ ಪದ್ಮರಾಗಾಧರೋಷ್ಠಿ. ರಮ್ಯಾಲೋಕಾ ಲಲಿತಗಮನ ಪದ್ಮರಾಗಾಧರೋಷ್ಠಿ. ಮಧ್ಯೆ ಕ್ಷಾಮ ಮಣಿವಿಲಯಿನಿ ಮೌಕ್ತಿಕಂ ವ್ಯಕ್ತಹಾಸ. ಮಧ್ಯೆ ಕ್ಷಾಮ ಮಣಿವಲಯಿನಿ ಮೌಕ್ತಿಕಂ ವ್ಯಕ್ತಹಾಸ. ಮಧ್ಯೆ ಕ್ಷಾಮ ಮಣಿವಲಯಿನಿ ಮೌಕ್ತಿಕಂ ವ್ಯಕ್ತಹಾಸ. ಶ್ಯಾಮಾ ನಿತ್ಯಂ ಹರಿತಮಣಿಭಿಃ ಶಾರ್ಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ಶ್ಯಾಮಾ ನಿತ್ಯಂ ಹರಿತಮಣಿಭಿರ್ಶಾರ್ಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ಶ್ಯಾಮಾ ನಿತ್ಯಂ ಹರಿತಮಣಿಭಿರ್ಶಾರ್ಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ಮಣಿಭಿಃ ಶಾರ್ಂಗಿಣಃ ಮಣಿಭಿಃ ಶಾರ್ಂಗಿಣಃ ಸಾಕ್ಷಾವತ್ತು. ಮನ್ಯೇ ಧಾತುರ್ಭವಸಿ ಮಹಿಳಾ ನಿರ್ಮಿತೌ ಮಾತೃಕಾ ತ್ವಂ. ಮನ್ಯೇ ಧಾತುರ್ಭವಸಿ ಮಹಿಳಾ ನಿರ್ಮಿತೌ ಮಾತೃಕಾ ತ್ವಂ. ಮನ್ಯೇ ಧಾತುರ್ಭವಸಿ ಮಹಿಳಾ ನಿರ್ಮಿತೌ ಮಾತೃಕಾ ತ್ವಂ. ಸ್ಥಿತ್ವಾ ಪೂರ್ವಂ ಕ್ವಚನ ಭವತಿ ಭದ್ರಪೀಠಸ್ಯ ಮಧ್ಯೆ. ಸ್ಥಿತ್ವಾ ಪೂರ್ವಂ ಕ್ವಚನ ಭವತಿ ಭದ್ರಪೀಠಸ್ಯ ಮಧ್ಯೆ. ಸ್ಥಿತ್ವಾ ಪೂರ್ವಂ ಕ್ವಚನ ಭವತಿ ಭದ್ರಪೀಠಸ್ಯ ಮಧ್ಯೆ. ರತ್ನೋದಂಚತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ರತ್ನೋದಂಚಿತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ರತ್ನೋದಂಚತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ರತ್ನೋದಂಚಿತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ಕಿಂಚಿತ್ ಅಂತೀರ ಗುಣಸೂಚಿ ಇಲ್ಲ. ರತ್ನೋದಂಚತ್ ಕಿರಣ. ರತ್ನೋದಂಚತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ರತ್ನೋದಂಚತ್ ಕಿರಣ ನಿಕರಾ ರಂಗಿಣಃ ಪಾದರಕ್ಷೆ. ಯಾಕೀರ್ಣಾನಾಂ ನೃಪತಿ ವಿರಹಾದ್ ದೇವಿ ವರ್ಣಾಶ್ರಮಾಣಾಂ. ಯಾಕೀರ್ಣಾನಾಂ ನೃಪತಿ ವಿರಹಾದ್ ದೇವಿ ವರ್ಣಾಶ್ರಮಾಣಾಂ. ಯಾಕೀರ್ಣಾನಾಂ ನೃಪತಿ ವಿರಹಾದ್ ದೇವಿ ವರ್ಣಾಶ್ರಮಾಣಾಂ. ನೂನಂ ಸೀಮಾ ವಿಭಜನ ಸಹಂ ನಿರ್ಮಮೇ ಸೂತ್ರಪಾತಂ. ನೂನಂ ಸೀಮಾ ವಿಭಜನಃ ಸಹಂ ನಿರ್ಮಮೇ ಸೂತ್ರಪಾತಂ. ನೂನಂ ಸೀಮಾ ವಿಭಜನ ಸಹಂ ನಿರ್ಮಮೇ ಸೂತ್ರಪಾತಂ. ಮಾತರ್ಮಂಜುಸ್ವನ ಪರಿಣತ ಪ್ರಾರ್ಥನಾ ವಾಕ್ಯಪೂರ್ವಂ. ಮಾತರ್ಮಂಜಸ್ವನ ಪರಿಣತ ಪ್ರಾರ್ಥನಾ ವಾಕ್ಯಪೂರ್ವಂ. मातर्मञ्जस्वन परिणत प्रार्थना वाक्यपूर्वम् निक्षिप्तायां त्वयि चरणयोः पादुके रङ्गभर्तुः। निक्षिप्तायां त्वयि चरणयोः पादुके रङ्गभर्तुः। निक्षिप्तायां त्वयि चरणयोः पादुके रङ्गभर्तुः। त्वय्यायत्तं किमपि कुशलं जानतीनां प्रजानां। त्वय्यायत्तं किमपि कुशलं जानतीनां प्रजानां। त्वय्यायत्तं किमपि कुशलं जानतीनां प्रजानां। पर्याप्तं तन्नकुलन भवत्यात्मनिक्षेपकृत्यम्। पर्याप्तं तन्न खलु न भवत्यात्मनिक्षेपकृत्यम्। पर्याप्तं तन्न खलु न भवत्यात्मनिक्षेपकृत्यम्। श्रीरंगनाथ दिव्यमणि पादुकाभ्यां नमः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः। पराक्रमः श्रीमते वेङ्कटेशाय चिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।